रक्तैः श्वेतैश्च पीतैर्नयनसुखकरैः पाटलैर्नैकवर्णैः कुन्दैरामोदराजैः सुविकसितदलैश्चन्द्रशुभ्रैः सुरम्यैः युक्तो यः सेवतीभिः सुरभितबकुलैः धर्तासि सर्वकर्तासि हर्तासि सर्वकारण भर्तासि रक्षितासि त्वम् अक्षरपुरुषोत्तम धन्योऽस्मि कृतकृत्योऽस्मि महद्भाग्यमहो मम इहैव मिलितौ साक्षाद् अक्षरपुरुषोत्तमौ दर्शनं श्रवणं साक्षात् प्रसादः स्पर्शनं तव कृपया लभ्यते नित्यम् उद्वर्तो वर्तते भूरि चित्तप्रसादवर्धकम् स्नानार्थमर्प्यते भक्त्या ब्रह्मणे परब्रह्मणे ॐ श्री स्वामिनारायणाय नमः अक्षरपुरुषोत्तमाय नमः ध्यायामि परमानन्दम् अक्षरपुरुषोत्तमम् दिव्यं दिव्यगुणोपेतं दिव्याभं दिव्यविग्रहम् ॐ श्री स्वामिनारायणाय नमः अक्षरपुरुषोत्तमाय नमः गुलालं कुङ्कुमं रक्तं हरिद्रापीतवर्णिका अर्प्यते धवलाबीरं ब्रह्मणे परब्रह्मणे ॐ श्री स्वामिनारायणाय नमः अक्षरपुरुषोत्तमाय नमः वेदधर्माभिरक्षार्थम् उपवीतं नवं शुभम् अर्प्यते यज्ञरूपाय ब्रह्मणे परब्रह्मणे अपूर्णं पूजने यद्यत् पूर्णं त्वत्कृपया भवेत् पूर्णः पूर्णत्वदायित्वम् अक्षरपुरुषोत्तम अद्यात्र मासोत्तमे मासे अमुकमासे अमुकपक्षे अमुकतिथौ अमुकवासरे यथा ज्ञानेन यथा मिलितोपचारद्रव्यैः ध्यानावाहनादिषोडशोपचारैः अन्योपचारैश्च अमुकनिमित्ते मया आचरिते अस्मिन् श्रीमहापूजाख्यकर्मणि यन्यूनातिरिक्तं तत्सर्वं भवतां गुरुवर्याणां वचनात् तथा च सतां वचनात् सर्वं परिपूर्णमस्तु अस्तु परिपूर्णम् ॐ श्रीर्वर्चस्वमायुष्यमारोग्यमाविधाच्छोभमानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः नश्यतु रोगिणां रोगः क्लेशः क्लेशवतां व्रजेत् निर्धनः सधनो भूयात् निर्बलः शक्तिमान् भवेत् माता पिता च पुत्री च मातामहः पितामहः पुत्रः कुटुम्बिनो मित्रं भवेयुः